अथ विघ्नेश्वर अष्टोत्तरशतनामस्तोत्रम्। ॐ विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजोऽव्ययः पूतो दक्षो द्विजप्रियः अग्निगर्भच्छिदिन्द्रश्री प्रदो वाणीप्रदो व्ययः सर्वसिद्धिप्रदः सर्वतनयः सर्वरीप्रियः सर्वात्मकः सृष्टिकर्ता देवोऽनेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुः चतुरशक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरर्ब्रह्मविदुत्तमः कालो ग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृती विद्वत्प्रियो वीतभयो गदीचक्रीक्षुचापधृत श्रीदोज उत्पलकरः श्रीपतिस्तुतिहर्षितः कुलाद्रिभेत्ताजडिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः अश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखद सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो निधिर्नाग राजयज्ञोपवीतवान् स्थूलकण्ठस्वयं कर्ता सामघोषः प्रियः परः स्थूलतुण्डोऽग्रणीर्धीरो वागीशः सिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग घेलनोत्सुकमानसः स्वलावण्यः सुधासार जिदमन्मथविग्रहः समस्तजगदाधारो मायीमूषकवाहनः हृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकं दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामानवाप्नोति सर्वविघ्नैः प्रमुच्यते। इति विघ्नेश्वराष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।